नमः सर्वेभ्यः। अद्य अहं भवतां पुरस्तात् काव्यहेतुम् अधिकृत्य परिचर्चामि। काव्यहेतुः इति पदे काव्यं तथा च हेतुः इति पदद्वयं वर्तते। तर्हि काव्यशब्दस्य यदि वयं परिचर्चां कुर्मः तर्हि काव्यपदं कवेः कर्म काव्यम् इत्युच्यते। कवेः यत् कर्म वर्तते, यत् कार्यं वर्तते, तर्हि कवेः कार्यं किं? रसास्वादनीयं। सहृदयेभ्यः रसास्वादनमेव प्रमुखतया कवेः कार्यं भवति। तर्हि तादृशं यत् कार्यं वर्तते तदेव काव्यपदेन उच्यते। तर्हि तत्र कविपदं च कव्रिवर्णे इत्यस्मात् धातोः निष्पद्यते। तर्हि कौति वर्णयति इति कविः, अर्थात यह घटना सहृदयानुकूलतया वर्णयति सः एव कविः उच्यते। तर्हि तादृशस्य कवेः यत् कर्म वर्तते तदेव काव्यपदेन उच्यते। तर्हि कविशब्दस्य च प्रयोगः सर्वप्रथमं वयं अथर्ववेदस्य तथा च यजुर्वेदस्य 40 अध्याये वयं द्रष्टुं शक्नुमः। तत्र सपर्यगात् शुक्रमकायमव्रणम् अश्नाविरं शुद्धमपापविद्धं कविर्मनीषी परिभू स्वयंभू यातात्यथोर्थान् विददाच्चास्वतीभ्यः समाः। अत्र ईश्वरस्य स्वरूपं वर्णितं वर्तते। तर्हि ईश्वरः कीदृशः वर्तते, तर्हि तत्र कविशब्दस्य अपि प्रयोगः वयं द्रष्टुं शक्नुमः। तर्हि सः एव ईश्वरः प्रथमः कविः वर्तते। अत एव अथर्ववेदे अपि उक्तम् अन्त्यसन्तं न जहाति अन्त्यसन्तं न पश्यति पश्यदेवस्य काव्यं न मार न जीयते। तर्हि देवस्य यत् देवः कः? ईश्वरः। तादृशस्य देवस्य यत् काव्यं वर्तते न स कदापि न ममार न च चीर्यते, कदापि जीर्णतामपि न प्राप्नोति। तर्हि तादृशं यत् काव्यम् ईश्वररूपी कवेः वर्तते तादृशं काव्यं पश्य इति आत्मानम् उद्दिश्य उपदिशति मंत्रः। तर्हि अत्र काव्यपदस्य प्रयोगं वयं द्रष्टुं शक्नुमः। तर्हि यद् काव्यं वर्तते लौकिकाः कवयः अपि तादृशं यत् लोके कामपि घटितां घटनाम् आदाय एव सहृदयानुकूलतया काव्यं रचयन्ति। तर्हि यथा रचनाकाले कालिदासप्रभृतयः बहवः कवयः काव्यं व्यरचुः, किन्तु सर्वे अपि तादृशाः कवयः न सञ्जाताः यादृशाः कवयः सहृदयान् आस्वादितवन्तः। तर्हि तादृशेषु कविषु किं सामर्थ्यं, कश्च हेतुः वर्तते येन माध्यमेन कवयः तादृशं काव्यं रचयितुं समर्थाः सञ्जाताः। तर्हि बहुविध आचार्यैः इमं सन्देहम् आदाय समाधानं कर्तुं बहवः आचार्याः प्रयतितवन्तः, तस्य समाधानमपि स्वस्वलक्षणग्रन्थेषु प्रस्तुतवन्तः। तर्हि तत्र कारणेषु त्रिविधानि कारणानि प्रमुखतया वयं सर्वेषु लक्षणग्रन्थेषु द्रष्टुं शक्नुमः। तर्हि तत्र सर्वप्रथमं यत् कारणं वर्तते अथवा हेतुः वर्तते सः हेतुः वर्तते प्रतिभा, द्वितीयः हेतुः वर्तते निपुणता, तृतीयः हेतुश्च वर्तते अभ्यासः। तर्हि एतेषां त्रयाणामपि काव्यनिर्माणे कवौ उपस्थितिः आवश्यकी। केषाञ्चित् इदम् अभिमतं वर्तते त्रयाणाम् उपस्थितिः आवश्यकी वर्तते, किन्तु केषाञ्चित् आचार्याणाम् अभिमतम् इदं वर्तते यत् त्रयाणाम् उपस्थितिः तत्र आवश्यकी न, किन्तु प्रतिभायाः एव कवौ उपस्थितिः यदि भवति तर्हि सः कविः काव्यं रचयितुं शक्नोति। किन्तु
तैः आचार्यैः अपि इदं स्वीकृतं वर्तते यत् प्रतिभा तु काव्यस्य साक्षात् कारणं वर्तते, किन्तु प्रतिभायाः अपि कारणद्वयं वर्तते। यत् तत्र प्रथमः यत् कारणं वर्तते तत् कारणम् अस्ति अदृष्टकारणं, द्वितीयः कारणं वर्तते दृष्टकारणं। तर्हि प्रतिभां प्रति दृष्टकारणेषु निपुणतायाः तथा च अभ्यासस्य तत्र ग्रहणं वर्तते। तर्हि प्रतिभां प्रति एतत् कारणद्वयं वयं वक्तुं शक्नुमः, किन्तु प्रतिभा साक्षात् साक्षात् अदृष्टं तथा च दृष्टं कारणं साक्षात् काव्यस्य कारणं न भवितुं शक्नोति, तथा च साक्षात् प्रतिभा एव कारणं भवति, अन्यच्च एतत् कारणद्वयं प्रतिभां प्रति कारणं भवति। तर्हि एतादृशेषु आचार्येषु प्रमुखः आचार्यः भामः, आनन्दवर्धनः तथा च जगन्नाथः वर्तते। तर्हि भामः स्वलक्षणग्रन्थे कथयति यत् काव्यं तु जायते जातु कस्यचित् प्रतिभावतः। कस्यचित् प्रतिभावतः एव काव्यं जायते, न तु सर्वेषां कवीनां काव्यं जायते। अपि तु ये प्रतिभावन्तः कवयः सन्ति तेषु कविषु एव काव्यं स्फुरति इति भामहस्य अभिमतं। पुनः आनन्दवर्धनः अपि ध्वन्यालोके प्रतिभाविषये वर्णनं करोति यत् न काव्यार्थविरामोऽस्ति यदि स्यात् प्रतिभागुणः। काव्यार्थस्य काव्यार्थः यः वर्तते तो काव्यस्य अर्थः तु प्रतीयमानार्थः एव वर्तते। तर्हि प्रतीयमानार्थं प्रति यदि प्रतिभागुणः कवौ वर्तते तर्हि प्रतीयमानार्थस्य कदापि विरामः न भवितुं शक्नोति। अपि तु प्रतिभागुणः यदि कवौ वर्तते तर्हि काव्यं सदैव फलति इति आनन्दवर्धनस्य। यतोहि सः अग्रे अपि गत्वा वदति यद् पुरातनकाव्यप्रबन्धेषु सत्सु अपि यदि पुरातनकाव्यप्रबन्धाः सन्ति यदि प्रतिभागुणः वर्तते, यतोहि तत्र प्रतिभा यदि वर्तते तर्हि पुरातनम् अपि किमपि वस्तु अथवा घटना वर्तते तां पुरातनघटनाम् आदाय अपि सः प्रतिभामाध्यमेन नूतनतया तस्य प्रस्तुतीकरणं करोति। एतादृशं सामर्थ्यं प्रतिभायां वर्तते, अतः प्रतिभागुणः कवौ आवश्यकमेव वर्तते। जगन्नाथेनापि रसगंगाधरे उक्तं प्रतिभा केवलं कारणं सा च काव्यघटनानुकूलशब्दार्थोपस्थितिः। यदि काव्यघटनानुकूलकाव्यस्य या घटना वर्तते यां घटनाम् आदाय कविः काव्यं लेखितुम् इच्छति तर्हि तादृशघटनानुकूल यदि कवौ घटनानुकूल यदि शब्दार्थयोः उपस्थितिः अथवा शब्दार्थयोः स्फुरणं भवति तर्हि स्फुरणे प्रतिभा एव हेतुः वर्तते इति जगन्नाथस्य अभिमतं वर्तते। तर्हि एते त्रयः आचार्याः काव्यं प्रति प्रतिभां प्रमुखतया कारणरूपेण अङ्गीकुर्वन्ति। अन्ये च केचन आचार्याः सन्ति ये आचार्याः तत्र प्रतिभा निपुणता अभ्यासः इति हेतुः तस्य काव्यस्य उद्भवे स्वीकुर्वन्ति। तेषु आचार्येषु प्रमुखाः आचार्याः वामनः, दण्डिः, राजशेखरः तथा च मम्मटः वर्तते। यतोहि वामनः वदति यद् कवित्वबीजं प्रतिभानं, कवित्वस्य यद् बीजं वर्तते सा एव प्रतिभा वर्तते। लोकोविद्या प्रकीर्णं च तस्य प्रतिभायाः एव काव्याङ्गानि वर्तन्ते, किन्तु अनेन आचार्येण अपि प्रमुखतया प्रतिभामेव काव्यं प्रति कारणं स्वीक्रियते। पुनः दण्डी अपि नैसर्गी च प्रतिभा सुतं च बहु निर्मलम् अमन्दश्चावियोगस्य कारणं काव्यसम्पदः इति दण्डिना अपि स्वग्रन्थे प्रतिपादितं वर्तते यत् काव्यं प्रति तु नैसर्गिकी प्रतिभा बहु निर्मलं श्रुतं तथा च अमन्दः नैरन्तर्येण अभ्यासः एव काव्यं प्रति कारणं वर्तते। तर्हि एतादृशानि त्रिविधानि अपि प्रतिभा निपुणता अभ्यासः एतानि काव्यं प्रति हेतुः वर्तते न च हेतवः। यतोहि मम्मटेन अपि स्वग्रन्थे लिखितं वर्तते यत् शक्तिर्निपुणतालोक काव्यशास्त्राद्यवेक्षणात् काव्यज्य शिक्षयाभ्यासः इति हेतुस्तदुद्भवे। शक्तिः निपुण
निपुणता अभ्यासः इति हेतुः तस्य काव्यस्य उद्भवे वर्तते। यतोहि वयं यदि अस्य अभिप्रायस्य स्वीकरणे अयं हेतुः वर्तते यद् यथा वयं किञ्चित् आम्रबीजं यदि वयं पश्यामः तस्मिन् आम्रबीजे यदि शक्तिः न भवति तर्हि तत्र वयं खादयुतानि कानपि पदार्थान् वयं तत्र स्थापयामः, जलं दद्मः, तर्हि अपि तत्र बीजे अङ्कुराः न जायन्ते, यतोहि तत्र शक्तेः अभावः वर्तते। तर्हि एवमेव अत्रापि मम्मटस्यापि इदमेव अभिमतं वर्तते, शक्तिस्तु आवश्यकी वर्तते एव, किन्तु शक्त्या सह निपुणता अभ्यासस्य अपि आवश्यकता वर्तते। यतोहि यदि निपुणता अभ्यासः न भवति तर्हि शक्तेः कुमार्गे गमनमपि सम्भवं तथा च सन्मार्गे गमनमपि सम्भवः वर्तते। तर्हि निपुणता अभ्यासेन तस्याः शक्तेः सन्मार्गे प्रेरणा भवति इति मम्मटस्य अभिप्रायः वर्तते। तर्हि शक्तिः नाम शक्यते यया सा शक्तिः, यया शक्त्या काव्यं निर्माणं कर्तुं वयं शक्नुमः तस्य नाम एव शक्तिः। कवित्वबीजरूपः संस्कारविशेषः, वासनारूपः संस्कारविशेषः एव शक्तिः। अस्य पर्यायवाचित्वेन अथवा अस्य पर्यायवाचित्वेन प्रतिभा इति पदस्य प्रयोगः वयं द्रष्टुं शक्नुमः। यदि शक्तिः नास्ति चेत् काव्यं यदि वयं लिखितवन्तः पुनरपि सः उपहसनीयः स्यात्। अतः कवौ तादृशं शक्तिस्तु आवश्यकी एव भवति। प्रज्ञायाः प्रतिभायाः यद् लक्षणं परिभाषा भट्टतोत्तकविना काव्यकौतिके कृता वर्तते यत् प्रज्ञा नवोन्मेषशालिनी प्रतिभा मता। नव उन्मेषशालिनी या प्रज्ञा वर्तते सा एव प्रतिभा। प्रज्ञायाः लक्षणं विद्याधरेण काव्यप्रकाशस्य यः टीकाकारः विद्याधरः वर्तते तेन तत्र टीकायां लिखितं वर्तते यत् त्रैकालिकी बुद्धिः प्रज्ञा। तर्हि त्रिषु कालेषु यत् नवम् उन्मेषयितुं यस्याः स्वभावः भवति तादृशी या प्रज्ञा वर्तते सा एव प्रतिभा स्वीकृता वर्तते। पुनः अभिनवगुप्तेनापि उक्तं यत् अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा प्रतिभा। अपूर्ववस्तु यस्य पूर्वं कदापि वर्णनं न कृतं, यादृशं वर्णनं न कृतमस्ति तादृशवस्तु निर्माणे तादृशवस्तुवर्णने या समर्था प्रज्ञा भवति सा एव प्रतिभा मता वर्तते। तर्हि एतादृशं प्रतिभायाः वर्णनं सर्वत्र अङ्गीकृतं वर्तते एव। पुनः निपुणता अपि आवश्यकी वर्तते। निपुणता याः अपरपर्यायवाची पदं व्युत्पत्तिः इति अपि वक्तुं शक्नुमः। यतो हि विशेषण उत्पत्तिः व्युत्पत्तिः, यतो हि कवौ विशेषण उत्पत्तिः केन माध्यमेन भवति लोकः। यदि कविः लोकस्य स्थावरजङ्गमात्मकस्य लोकस्य यदि कविः ज्ञानं करोति तर्हि तत्र विशेषेण योग्यता आगच्छति, वर्णनयोग्यता, घटनायाः वर्णनयोग्यता आगच्छति। पुनः यद् शास्त्राणाम् अध्ययनं करोति, बहुविधशास्त्राणि सन्ति यथा काव्यशास्त्रं, छन्दःशास्त्रं, व्याकरणशास्त्रं, कलाशास्त्रं, गजशास्त्रं, तुरगशास्त्रं, खड्गशास्त्रम्, एतादृशां सर्वेषां शास्त्राणां यदि अध्ययनं कविः करोति तेन माध्यमेन अपि निपुणता आगच्छति। महाकविसम्बन्धिनां ये महाकवयः सञ्जाताः वर्तन्ते तेषां कवीनां यदि वयं काव्यं पठामः चेदपि कवौ योग्यता निपुणता आगच्छति। आदिपदात् इतिहासादीनामपि अध्ययनम् आवश्यकं भवति, तेन माध्यमेन एव कवौ निपुणता आगच्छति। पुनः अभ्यासः अपि आवश्यकः। तर्हि केषां समीपे अस्माभिः अभ्यासः करणीयः, ये काव्यं कर्तुं जानन्ति, ये विचारयितुं जानन्ति, तर्हि तेषां करणे तेषां सम्मुखे वयम् उपविश्य काव्यं कुर्मः, पुनः विचारं कुर्मः। यदि एतत् पदं रसानुकूलः वर्तते अथवा एतादृशं वर्णनं रसानुकूलः वर्तते अथवा न, तर्हि एतत् सर्वं यदि वयं विचार्य यदि कुर्मः तदेव महाकवित्वलाभः वयं प्राप्तुं शक्नुमः। तर्हि एतानि सर्वाणि कारणानि केवलं
काव्यनिर्माणे एव न, अपि तु सर्वत्र वयमपि द्रष्टुं शक्नुमः यत् एतादृशानि सर्वाणि कारणानि आवश्यकानि अपि भवन्ति एव। यतो यदा वयं पाठयामः छात्रान्, तर्हि यदि तत्र अध्यापनत्वविशेषशक्तिः अध्यापके न भवति तर्हि सः कियदपि विद्वान् भवेत् अथवा तत्र नैपुण्यं सः शास्त्रेषु कियदपि प्राप्नुयात् अथवा अभ्यासं कुर्यात्, किन्तु सः पाठने न समर्थः भवति। छात्राः तस्य पाठनेन पाठनकाले आनन्दं न प्राप्नुवन्ति। अतः केवलम् एतादृशानां त्रयाणां हेतूनाम् अत्रैव आवश्यकता न, वयं सर्वेषु कार्येषु एतादृश कारणानाम् आवश्यकतां पदे पदे अनुभवितुं शक्नुमः। धन्यवादः इति उक्त्वा विरमामि। नमो नमः।